आब्रह्मभुवनाल्लोकाः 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 पुनरावर्तिनोऽर्जुन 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 मामुपेत्य तु कौन्तेय मामुपेत्य तु कौन्तेय मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते पुनर्जन्म न विद्यते पुनर्जन्म न विद्यते आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते।